पतये नमो नमो उष्णेशनेगिरिधराय गुरुञ्जानां पतये नमो नमः ईशमब्जानन्दादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिष्ठानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विश्रियभ्यश्च वो नमो नमः अस्मभ्यो विद्यभ्यश्च वो नमो नमः आदिभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो जागरभ्यश्च वो नमो नमः शिष्टभ्यो दावभ्यश्च वो नमो नमः सभाभ्यश्च सभावतिभ्यश्च वो नमो नमः अस्मभ्यो अस्मभ्यश्च वो नमः नमः व्याधिनेभ्यो विविच्यन्तेभ्यश्च वो नमो नमः वनाभ्यश्च ब्रह्मदेभ्यश्च वो नमो नमः गच्छेभ्यो गच्छमदिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपदिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यश्च वो नमो नमः हृदयार्थेभ्यश्च वो नमो नमः रथेभ्यो रथपदिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः सप्तभ्यश्च ग्रहेभ्यश्च वो